विष्णुयामदेवाः भद्रं पश्येमाक्षिभिर्यजत्राः विरैरङ्गैः स्तुष्ट्वागं स्वस्तिनो विरव्यशेमदेवहि तञ्जदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ सहनाववतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै ओम शांति शांति शांति। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवधवं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरार्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि मम ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरदरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संविदा सन्धिः शैषा गणेशविद्या गणकऋषिः निचृतगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् दन्तं चतुर्हस्तं पाशमङ्कुशधारिणं मृदञ्जवरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पणं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परं ध्यायन्ति यो नित्यं स योगी योगिनां वरः ॐ नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय यैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। देवा वन्दनो यतो विष्णुर्विडक्रमे पृथिव्यां सप्तधामोभिः इदं विष्णुर्विडक्रमे त्रेधानि दहदेपदां समूलमस्यवां सुरे त्रीणि पदाविडक्रमे विष्णुर्गोपादाभ्यः अतो धर्माणि धारयन् विष्णो कर्माणि पश्यत यतो वृतानि वसुपते इन्द्रसयुज्यसखा तद्विष्णो परमं पदं सदा पश्यन्ति सूरयाः दिवीव चक्षुरातदं तद्विप्रास विपन्यवो नागर्वांसस्मिन्दते विष्णो यः परमं पदम् ॐ त्वामहीनां समराजं चर्षणीनां देवी जनतृजी जनतभद्रा जनतृजी जनत देवस्य तवास विदुप्रसवेष्णोर्बाहुभ्यां पूष्णोस्ताभ्यां मग्ने तेजसा सूर्यस्य वरुणेन्द्रस्येन्द्रियेणाभिषिञ्जामि अमृताभिषेकोऽस्तु शान्तिपुष्टिस्तुष्टिश्चास्तु।